नमः सर्वेभ्यः। अद्य आरभ्य प्रौढमनोरमायाः अजन्तस्त्रीलिङ्गप्रकरणादारभ्य अस्मान् अध्यापयितुम् उपस्थिताः सन्ति आचार्याः गणेश्वरनाथ झावर्याः। तेषां वयं हार्दं स्वागतं व्याहरामः। कार्यशालायाः संयोजकान् सम्प्रार्थये वस्तुभिः स्वागतं व्याहरन्तु। चित्रं भवेत्। उपविशन्तु। आप भवन्तः भी सर्वे आगच्छन्तु। अभिनव महोदय भवन्तु। कार्तिक जी। अच्छा उधर अभिनव जी आइए। किरण इधर पकड़ लो। इधर स्वागतम आचार्याणां। आचार्याः अस्मदीयाः अस्मद्विश्वविद्यालयस्य मूर्धन्यः विद्वांसः अथापि कार्यशालायाः सम्प्रदाय औचित्यानुरोधेन वाचिकं स्वागतं कुर्वन्तु इति संयोजकान् आचार्यान् पाण्डेयवर्यान् सम्प्रार्थये। स्वतंकांतिजित स्मर वल्लभा स्मितमुखी शरदिंदु समानभा प्रलय कालसितांबुहासिनी स्फुरतु मे हृदि विंध्य निवासिनी स्फुरतु मे हृदि विंध्य निवासिनी। परम सम्माननीयाः अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य रत्नभूताः व्याकरण शास्त्रस्य मूर्धन्याः विद्वांसः आचार्याः गणेश्वरनाथ झावर्याः अथ च अस्माकं विद्याशाखायाः सर्वेपि प्राध्यापकाः अथ च प्रियांसः छात्राः। भवन्तः जानन्ति एव यत् अस्माकं वर्गे ये अध्यापयितुं समागच्छन्तः सन्ति तेषां पार्श्वे नूनमेव किञ्चित् वैशिष्ट्यं विद्यते। तत्र इदानीं ये भवतः सर्वान् पाठयितुम् अध्यापयितुं समागताः सन्ति ते वस्तुतः पदवाक्य प्रमाणज्ञाः वर्तन्ते। पदवाक्य प्रमाण पारावारिण्याः इति विशेषणम् एतेषु एव तावत् एतद् विशेषणं संघटते। सम्यक् तावत् एतद् विशेषणं यदस्ति तत् मया इत्थम् अनुभूयते यत् एतादृशाः आचार्याः ये सन्ति तेषां कृते एव तावत् इदं विशेषणं दीयते। तादृशाः आचार्याः सन्ति अस्माकं समेषां प्रियाः, अत्यन्तं प्रियाः, विनयशीलाः, विद्या सम्पन्नाः सन्तोपि एते विनयशीलाः अपि वर्तन्ते। एतेषाम् अध्ययनं काश्यां जातं। एतेषां ये गुरुवः भवन्ति तेपि स्वनामधन्याः आचार्याः वर्तन्ते। ते परम गुरुवः। यतोहि अस्माकं गुरुवः आचार्य राममनोहर मिश्र महोदयाः मिश्र गुरुचरणाः तेपि तेषां सकाशे एव मिश्र गुरुचरणाः अपि तत्रैव अधीतवन्तः इति एते जानन्ति। अस्माकं गुरूणां ये गुरुवः परम गुरुवः ते तस्मात् तावत् अध्ययनं एते कृतवन्तः। तेषां पार्श्वे भूतिटीका तावत् सम्पूर्णा भूतिटीका कण्ठे आसीत्। पुस्तकदर्शनस्य आवश्यकता नासीत् तेषां। तदवत् इदानीम् एते वर्तन्ते। भूतिटीका सर्वापि एतेषां
बुद्धौ वर्तते। यद्यपि एते इदानीं मूर्धन्याः वैयाकरणाः वर्तन्ते, तथापि न्यायशास्त्रेपि एतेषाम् अद्भुता गतिः वर्तते, मीमांसायामपि तथैव वेदान्तशास्त्रम् इदानीमेव श्रुतं यत् वेदान्तशास्त्रस्य यावन्तः मूर्धन्याः ग्रन्थाः सन्ति, ते सर्वेपि ग्रन्थाः एते अधीतवन्तः, तान् सर्वानपि ग्रन्थान् एते पठितवन्तः। तादृशाः आचार्याः सन्ति, आचार्याः गणेश्वरनाथ झावर्याः। यदा कदापि ममापि कुत्रचित् यदि सन्देहः जागर्ति तर्हि एते तावत् एके सन्ति आचार्याः ब्रजभूषण ओझा महोदयाः, ते समाधानं यच्छन्ति। अथ एतेपि मध्ये मध्ये मम तावत् समाधानं यच्छन्ति। तादृशाः आचार्याः मूर्धन्याः एते वैयाकरणाः सन्ति। अतः एतान् प्राप्य वयं धन्यधन्याः। अतः एतेषाम् इदानीं परिसरपक्षतः अथ च निदेशकपक्षतः अथ च अस्माकं व्याकरणविद्याशाखापक्षतः, यतोहि कुलपतिवर्यैः तावत् एतत् सर्वं परिकल्पितं विद्यते। अतः अस्माकं कुलपतीनां पक्षतः एतेषां हार्दिकं स्वागतम् अभिनन्दनं प्रकल्प्य इदानीं साक्षादेव एतेषां पार्श्वे गत्वा एतेषां पार्श्वे निवेदनमस्ति यत् एते भवतः सर्वान् पाठयन्तु, स्व आशिषा इदानीम् उद्बोधयन्तु। इदानीम् आचार्याः गणेश्वरनाथ झावर्याः। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। परम पूज्यानां लोकोत्तरा दुष्य वैदुष्य विभूषितानां सुता विशेष स्नेह सुधा सिक्त मानसानां पांडे गुरुचरणानां चरणारविंदयोः सश्रद्धं साष्टांगं प्रणिपत्य अत्र उपस्थितानां विदुषां भागवत महोदयानां एवञ्च नरेश महोदयानां अथ च किरण महोदयानां नवोदितानां विदुषांच चरणयोः प्रणिपत्य गुरुचरणानाम् आज्ञानुसारेण यथामति प्रौढमनोरमा ग्रन्थस्य शब्दरत्न सहितस्य व्याख्यानम् अचिररितः इत्यस्मात् सूत्रात् आरभ्यते। तत्र त्रिपदात्मकं रादेश विधायकं सूत्रमिदं वर्तते। अचि इति सप्तम्यन्तं पदं, र इति प्रथमान्तं पदं, ऋतः इति षष्ठ्यन्तं पदम्। अस्मिन् सूत्रे अष्टन् आविभक्तौ इत्यस्मात् सूत्रात् विभक्तौ इति सप्तम्यन्तं पदम् अनुवर्तते। अथ च अंगस्य इत्यस्यापि अधिकारः, यतोहि सप्तमाध्यायस्य द्वितीयपादस्य 10 संख्याकं सूत्रमिदं वर्तते। अस्मिन् सूत्रे अंगस्य इत्यस्यापि अधिकारः अंगाधिकारस्य आपादसमाप्तेः सिद्धान्तितत्वात्। एवञ्च त्रिचतुरोः स्त्रियां तिस्रि चतस्री इत्यस्मात् सूत्रात् तिस्रि चतस्री इति पदस्यापि अनुवृत्तिः अत्र सूत्रे वर्तते। तथा च अचीति पदं विभक्तौ इत्यत्र विशेषणं, यतोहि अचि इत्यत्र सप्तमी वर्तते,
विभक्तौ इत्यत्रापि सप्तमी वर्तते। तथा च यत्र उभयोः पदयोः एका विभक्तिः भवति तादृश स्थले अर्थात समान विभक्तिक स्थले येन विधिस्तदन्तस्य इति सूत्रेण तदन्त विधिः भवति। अचि इत्यत्रापि सप्तमी विभक्तौ इत्यत्रापि सप्तमी वर्तते। अतः येन विधिस्तदन्तस्य इति सूत्रेण तदन्त विधिः प्राप्तः। तं प्राप्तमपि तदन्त विधिं यस्मिन् विधिस्तदादा बलग्रहणे इत्यनया परिभाषया प्रबाध्य तदादि विधौ च अचि विभक्तौ इत्यस्य अजादि विभक्तौ इत्यर्थः। तथा च अजादि विभक्तौ इत्यत्र औपश्लेषिकाधिकरण बोधक सप्तमी वर्तते। औपश्लेषिकाधिकरण बोधक सप्तम्यंत पद घटिते शास्त्रे निर्दिष्टात् पूर्वस्य इति पदद्वयम् उपतिष्ठते इत्यर्थिकया तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यनया परिभाषया निर्दिष्टे पूर्वस्य इति पदद्वयस्य उपस्थित्या अजादि विभक्त्यव्यवहित पूर्वत्व विशिष्टयोः तिस्रि चतस्री इत्यनयोः अवयवस्य ऋकारस्य रेफादेशस्य इति सूत्रार्थः लभ्यते। तस्य अस्य सूत्रस्य उदाहरणं स्त्रीत्वे विद्यमानात् त्रिशब्दात् बहुत्व विवक्षायां जस् प्रत्यये त्रि जस् इति स्थिते अनुबंध लोपे त्रि अस् इति स्थिते अत्र इको यणचि इति सूत्रेण यणादेशः प्राप्तः। अथ च जसि च इति सूत्रेण गुणादेशः प्राप्तः। प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्ण दीर्घादेशश्च प्राप्तः। सर्वानपि प्राप्तान् विधिं प्रबाध्य त्रिचतुरोः स्त्रियां तिस्रि चतस्री इति सूत्रेण रेफादेशः विधीयते। तेन तिस्रः इति प्रयोगस्य सिद्धिः भवति। प्राप्तानां विधीनां कथं बाधकत्वम् इति प्रौढमनोरमायां भट्टोजी दीक्षितेन स्वयमेव व्याख्यानं करिष्यते। तस्मात् कथं बाधकत्वम् अस्ति इति नोच्यते इति कौमुदी ग्रन्थः। अत्र अचिररितः इति सूत्रे यदि ऋतः इति पदस्य उपादानं न स्यात् शंका कुतः? त्रिचतुरोः स्त्रियां तिस्रि चतस्री इत्यस्मात् सूत्रात् तिस्रि चतस्री इति पदस्य अत्र सूत्रे अनुवृत्तिः वर्तते। तिस्रि चतस्री इति पदं लुप्त षष्ठ्यन्ततया अत्र सूत्रे स्वीक्रियते सिद्धान्ते ऋतः इति पदानुरोधेन। तथा च तिस्रि शब्दावयवस्य ऋकारस्य अजादि विभक्तौ परतः रेफादेशः चतस्रि शब्दावयवस्य ऋकारस्य स्थाने अजादि विभक्तौ परतः रेफादेशः इति सूत्रस्य अर्थः। एवञ्च तिस्रि चतस्री इदं पदं लुप्त षष्ठ्यन्तं पदं वर्तते। अत्र ऋतः इति ग्रहणं मास्तु यतोहि अलोन्त्य परिभाषया तिस्रि शब्दावयवस्य अन्त्यत्व विशिष्ट अलपद बोध्यस्य ऋकारस्य स्थाने रेफादेशः भविष्यति। तर्हि सूत्रे ऋतः इति पदस्य ग्रहणं किमर्थम्? तत्र उच्यते ऋतः इति पदस्य ग्रहणाभावे अत्र सूत्रे त्रिचतुरोः स्त्रियां तिस्रि चतस्री इत्यस्मात् सूत्रात् तिस्रि चतस्री इति पदस्यैव अनुवृत्तिर्भवति न तु त्रिचतुरोः इति पदस्य इति निर्णयः न स्यात्। तथा च त्रिचतुरोः इत्यस्यापि अनुवृत्तिः संभाव्येत। अस्यां स्थितौ सूत्रस्य अर्थः स्यात् त्रिचतुरोः रेफादेशस्यात् अजादि विभक्तौ। एवञ्च त्रिचतुरोः स्त्रियां तिस्रि चतस्री इति सूत्रस्य अधः सूत्रम् अपवादभूतं सूत्रं स्यात्। एवञ्च इष्टस्य प्रयोगस्य सिद्धि न स्यात्
अतः सूत्रे रीतः इति पदस्य ग्रहणं कृतं वर्तते। यदा रीतः इति पदस्य ग्रहणं क्रियते तदा पूर्वसूत्रात् त्रिचतुरोः स्त्रियां तिसृचतस्री इत्यस्मात् सूत्रात् त्रिचतुरोः इति पदस्य अनुवृत्तिर् न भवति। यतोहि यदि अनुवृत्ति क्रियेत तर्हि त्रिचतुरोः इत्यत्र अवयव षष्ठी वाच्या एवञ्च त्रिशब्दावयवत्वं ऋकारे न संभवति। अतः सामर्थ्य अर्थात अन्वयस्य बाधा अत्र सूत्रे त्रिचतुरोः स्त्रियां तिसृचतस्री इत्यस्मात् सूत्रात् तिसृचतस्री इति ऋकारान्तयोः शब्दयोरेव अनुवृत्तिः भवति। अतएव काशिकायां तिसृचतस्री इत्यनयोः प्राप्त्यर्थं सूत्रे ऋतः इति ग्रहणं कृतम् इति काशिकायाम् उक्तं वर्तते। अत्र ऋतः इत्यत्र तपरकरणं किमर्थं? यतोहि त्रिचतुरोः स्त्रियां तिसृचतस्री इति सूत्रे यः ऋकारः वर्तते सः ऋकारः ह्रस्व ऋकार एव। अन्यत्र तपरकरणं किमर्थं क्रियते? दीर्घादि व्यावृत्त्यर्थं। किन्तु तिसृशब्दावयव ऋकारः कदाचित् दीर्घो न भवति, ह्रस्व एव भवति। अतः दीर्घस्य अप्राप्तत्वेन तन्निवृत्त्यर्थं सूत्रे तपरकरणम् अनावश्यकं। तर्हि तपरकरणं किमर्थं कृतम् इति प्रश्नः। यद्यपि अयं विचारः प्रौढमनोरमायां टीकायाम् इत्यादिषु ग्रन्थेषु न वर्तते, तथापि मया यथा चिन्तितं तथा गुरुचरणानां चरणयोः निवेद्यते। अत्र यदि तपरकरणं न क्रियेत तथा सति अचि उहु अचि र उहु इति सूत्रस्वरूपं स्यात्। तपरकरणाभावे ऋतः इत्यत्र षष्ठी विभक्ति वर्तते। यदि तपरकरणं न क्रियते चेत् ऋ शब्दस्य षष्ठी विभक्तौ उह् इति रूपम्। एवञ्च अचि रः उह् इति सूत्रस्वरूपं स्यात्। अत्र अचि र उह् इति सूत्रस्वरूपे रः इति षष्ठ्यन्तं पदं प्रथमान्तं वा उह् इति षष्ठ्यन्तं पदं प्रथमान्तं वा इति संदेहः स्यात्। एवञ्च संदेहे सति व्याख्यानेन निर्णयः कर्तव्यः स्यात् यत् रः इति प्रथमान्तं पदं वर्तते, उह् इति षष्ठ्यन्तं पदमेव अस्ति। रीपदबोध्यस्य स्थाने एव रेफादेशः विधीयते। इत्येवं रीत्या व्याख्यानेन निर्णयः कर्तव्यः स्यात् यत् उह् इति प्रथमान्तं पदं न वर्तते, अपितु षष्ठ्यन्तं पदमेव अस्ति। तिसृचतस्री इत्यनयोः इति पदस्य अनुवृत्ति सामर्थ्या। तस्मात् व्याख्यानेन निर्णयः कर्तव्यः। अतः व्याख्यानेन निर्णयः क्रियते चेत् मनोव्यापार रूपं गौरवं भवति। अतः तत् गौरवं मा भूत् इति कृत्वा ऋतः इत्यत्र तपरकरणं स्पष्ट प्रतिपत्त्यर्थं संदेहो मा भूत् एतदर्थं भगवता पाणिनिना अत्र तपरकरणं कृतं वर्तते। सिद्धान्तकौमुद्याम् अस्य सूत्रस्य व्याख्यानावसरे गुणदीर्घ उत्वानाम् अपवादः इति उक्तं भट्टोजी दीक्षितेन। एतत् भाष्य पर्यालोचनया अचिररितः इति सूत्रेण विधीयमानः रेफादेशः गुणस्य प्रथमयोः पूर्वसवर्णः इति सूत्रेण प्राप्तस्य पूर्वसवर्णदीर्घस्य एवञ्च ऋत उत् इति सूत्रेण प्राप्तस्य उत्वस्य च अपवादः वर्तते रेफादेशः इति पंक्त्यर्थः। इदानीं कथम् अपवादता वर्तते इत्याकांक्षायां प्रौढमनोरमायां भट्टोजी दीक्षितेन तिस्रः तिष्ठन्ति इत्यत्र तिष्ठन्ति इति पदं तिस्रः इत्यस्य प्रथमान्तता बोधनाय तिष्ठन्ति इति पदं वर्तते। एवञ्च स्त्रीत्वे अर्थे विद्यमानात् त्रिशब्दात् बहुत्व विवक्षायां जस् प्रत्यये त्रि जस्
इति स्थिते अनुबन्धलोपे अत्र इको यणचि इति सूत्रेण यणादेशः प्राप्तः तं प्रबाध्य परत्वात् प्रथमयोः पूर्वसवर्ण इति सूत्रेण पूर्वसवर्ण दीर्घादेशः प्राप्तः तं प्रबाध्य जसि च ह्रस्वान्ताङ्गस्य गुणः स्यात् जसि इति सूत्रेण गुणः प्राप्तः इदानीं तम् अथ च ऋतोङि सर्वनामस्थानयोः ऋदन्ताङ्गस्य गुणः स्यात् ङि सर्वनामस्थानयोः परयोः इत्यर्थकेन ऋतोङि सर्वनामस्थानयोः इति सूत्रेण अत्र गुणः प्राप्तः वर्तते। एवञ्च गुणस्य प्राप्तिः द्वाभ्यां शास्त्राभ्याम् अत्र वर्तते, जसि च इति शास्त्रेण अथ च ऋतोङि सर्वनामस्थानयोः इति शास्त्रेण। एवञ्च सूत्रचतुष्टयस्य अत्र प्राप्तिः वर्तते। तादृशं सूत्रचतुष्टयं प्रबाध्य अचिररितः इति सूत्रेण अपवादत्वात् रेफादेशः विधीयते। एवञ्च त्रि स र अस् इति स्थिते अत्र अज्झीनं परेण संयोज्यम् इति सूत्रेण इति नियमेन वर्णसम्मेलने कृते तिस्रस् इति जाते सकारस्य स्थाने रुत्व विसर्गे कृते तिस्रः इति प्रयोगस्य सिद्धिः भवति। एवमेव तिस्रः पश्य पश्य इति पदम् आवश्यकं नास्ति। तिस्रः पश्य अत्र पश्य इति पदं तिस्रः इत्यस्य कर्म द्वितीयान्तता बोधनार्थं पश्य इति पदं वर्तते। एवञ्च स्त्रीत्वे अर्थे विद्यमानात् त्रिशब्दात् कर्मगत बहुत्व विवक्षायां शश प्रत्यये अनुबन्धलोपे त्रि शश इति स्थिते अत्र इको यणचि इति सूत्रेण यणादेशः प्राप्तः तं प्रबाध्य परत्वात् प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्ण दीर्घ एकादेशः प्राप्तः तदपि अपवादत्वात् प्रबाध्य अचिररितः इति सूत्रेण अत्र रेफादेशः विधीयते। तेन तिस्रः पश्य इति प्रयोग घटक तिस्रः इति द्वितीया बहुवचनान्तस्य रूपस्य सिद्धिर्भवति। एवञ्च तिस्रस्तिष्ठन्ति इत्यत्र गुणबाधकत्वम् अपवादत्वात् तिस्रः पश्य इत्यत्र प्रथमयोः पूर्वसवर्णे इति सूत्रे प्रथमयोः पूर्वसवर्णः इति सूत्रेण विधीयमानस्य पूर्वसवर्ण दीर्घस्य अपवादत्वात् बाधकत्वम्। तिस्रः आगतः आगतः इति पदं तिस्रः इत्यस्य पंचम्यन्तता बोधनार्थं तिस्रः आगतः इति पदं वर्तते मनोरमायाम्। एवञ्च त्रिशब्दात् पंचमी विभक्तौ नसि अनुबन्धलोपे त्रि अस् इति स्थिते अत्र ऋत उत प्रियतिस्रः तर्हि प्रियाः त्रयः सम्यक् न भवति। ओहो प्रियाः तिस्रः यस्याः इति बहुव्रीहि समासे प्रियत्रिशब्दात् अपादान गत एकत्व विवक्षायां
ङसि प्रत्यये अनुबंध लोपे प्रियत्रि अस् इति स्थिते अत्र इको यणचि इति सूत्रेण यणादेशः प्राप्तः प्राप्तं यणादेशं प्रबाध्य रित उत इति सूत्रेण पूर्वपरयोः ङसि ङस् रितः ङसि ङस् सम्बन्धिनोः अचोः परयोः पूर्वपरयोः स्थाने उत एकादेशः स्यात् इत्यर्थकेन रित उत इति सूत्रेण उदादेशः प्राप्तः तं प्राप्तम् उदादेशं बाधयित्वा अपवादत्वात् अचिररितः इति सूत्रेण रेफादेशः भवति तेन प्रियतिस्रः आगतः इति वाक्यघटक प्रियतिस्रः इति प्रयोगस्य सिद्धिर्भवति। एवमेव प्रियतिस्रः स्वं स्वं इति पदं प्रियतिस्रः इत्यस्य षष्ठ्यन्तता बोधनार्थं स्वं इति पदस्य प्रयोगः कृतो वर्तते। प्रियतिस्रः स्वं इत्युक्ते प्रियतिस्रि पदार्थनिष्ठ स्वामित्वनिरूपित सत्ववत् इत्यर्थबोधनाय प्रियतिस्रः स्वं इति पदस्य प्रयोगः। तेन प्रियतिस्रः इत्यस्य पंचम्यन्तता न वर्तते अपितु षष्ठ्यन्तता एव। तथा च अत्रापि प्रियत्रि शब्दात् स्त्रीलिंगे विद्यमानात् प्रियत्रि शब्दात् षष्ठ्यै संबंधगत एकत्व विवक्षायां ङस् प्रत्यये अनुबंध लोपे प्रियत्रि अस् इति स्थिते अत्र रित उत इति सूत्रेण पूर्ववत् उदेकादेशः प्राप्तः तं प्राप्तमपि उद एकादेशम् अपवादत्वात् प्रबाध्य अचिररितः इति सूत्रेण रेफादेशः विधीयते। तेन प्रियतिस्रः स्वम् इति वाक्यघटक प्रियतिस्रः इति षष्ठ्यन्तस्य प्रयोगः षष्ठ्यन्तस्य रूपस्य सिद्धिर्भवति। इत्येवं क्रमेण अचिररितः इति सूत्रेण विधीयमानः रेफादेशः गुणस्य अथ च सवर्णदीर्घ प्रथमयोः पूर्वसवर्णः इति सूत्रेण विधीयमानस्य सवर्णदीर्घस्य रित उत इति सूत्रेण विधीयमानस्य उत्वस्य च अपवादः रेफादेशः भवति इत्यभिप्रायेण सिद्धान्तकौमुद्यां गुणदीर्घोत्वानाम् अपवादः इयं पंक्तिः भट्टोजीदीक्षितेन निगदिता वर्तते। अत्र अपवाद विषये द्वौ पक्षौ स्तः बाध्य सामान्य चिंता पक्षः अथ च मनोरमायाम् अस्ति मूले अस्ति बाध्य सामान्य चिंता पक्षः अथ च बाध विशेष चिंता पक्षः। एवंच बाध्य विशेष चिंता पक्षे अर्थात बाध विशेष चिंता पक्षे गुण दीर्घ उत्वानाम अपवादता न वर्तते अपितु बाध सामान्य चिंता पक्षे गुण दीर्घ उत्वानाम अपवादता वर्तते। बाध सामान्य चिंता पक्ष इत्यस्य अर्थः मद विषये यद्यत् प्राप्तं तत्सर्वं मया बाध्यते। एवंच अचिररितः इति सूत्र विषये यस्य यस्य विधेः प्राप्तिः वर्तते तं तं विधिम् अचिररितः इति सूत्रं बध्नाति। एवंच अचिररितः इति सूत्रस्य विषये गुणस्य प्राप्तिः वर्तते सवर्ण दीर्घस्य प्राप्तिः वर्तते उत्वस्य च प्राप्तिः वर्तते। अतः बाध सामान्य चिंता पक्षे अचिररितः इति सूत्रेण विधीयमानस्य रेफादेशस्य गुण दीर्घ उत्वानाम् अपवादता सिद्ध्यति। अत्र प्रश्नः स्यात् यत् द्वौ पक्षौ स्तः बाध सामान्य चिंता पक्षः बाध विशेष चिंता पक्षः तर्हि कुत्र बाध सामान्य चिंता पक्षः अंगीकरणीयः कुत्र बाध्य सामान्य चिंता पक्षः अंगीकरणीयः इत्याकांक्षायां भट्टोजीदीक्षितैः उच्यते यत् यथा व्याकरणशास्त्रे व्यक्तिपक्षः जातिपक्षश्च आश्रितो वर्तते। पदानां क्वचित् व्यक्ति अर्थः क्वचित् जाति अर्थः उभयत्रापि शास्त्रं प्रमाणं वर्तते। स्वरूपाणाम् एकशेष एक विभक्तौ इति सूत्रारंभ सामर्थ्यात् पदानां व्यक्तिः अर्थः इत्यवगम्यते। एवंच अथ च अणुदित सवर्णस्य च प्रत्ययः इति सूत्रे
अणग्रहणं कुर्वतः पाणनेः व्यक्तिपक्ष एव अभिप्रेतो वर्तते एवञ्च व्यक्तिपक्षे स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रं प्रमाणं वर्तते अनुदित सवर्णस्य च प्रत्ययः इति सूत्रे अणग्रहणं च प्रमाणं वर्तते तेन व्यक्तिपक्षः अपि व्याकरणशास्त्रे क्वचित् आश्रियते क्वचित् जातिपक्षः अपि आश्रियते जातिपक्षे अपि प्रमाणं वर्तते जातिपक्षे अणग्रहणस्य प्रत्याख्यानपरकं भाष्यं प्रमाणं वर्तते अथ च सकृद्गतौ विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति परिभाषा अपि जातिपक्षे प्रमाणभूता वर्तते एवञ्च व्यक्तिपक्षः जातिपक्षः उभयविधोऽपि पक्षः शास्त्र प्रमाण सिद्धो वर्तते तथापि लक्षानुरोधेन क्वचित् व्यक्तिपक्षः क्वचित् जातिपक्षः यथाश्रीयते तदवत् लक्षानुरोधेन अत्र शास्त्रे क्वचित् बाध सामान्य चिंता पक्षः क्वचित् बाध विशेष चिंता पक्षश्च आश्रियते अत्र अचिररितः इति सूत्रेण विधीयमानस्य रेफादेशस्य अपवादता बाध सामान्य चिंता पक्षाभिप्रायेण स्वीकृता वर्तते तस्मात् लक्षानुरोधात् अत्र बाध सामान्य चिंता पक्ष एव आश्रियते इति भट्टोजि दीक्षितस्य मतं वर्तते प्रौढ़ मनोरमायाम् एकं प्रघट्टकं समाप्तम् अतः भवन्तः यदि वदन्ति तदनन्तरम् अग्रे अहं व्याख्यानं करिष्यामि एकस्य प्रघट्टकस्य समाप्तिः जाता ग्रन्थे न आरम्भतः आदौ अहं व्याख्यानं करिष्यामि तदनन्तरं भवन्तः पठन्ति चेत् सम्यक्तया बुद्धौ आगमिष्यति पठन्तु गुणदीर्घोत्वानामिति तिस्रस्तिष्ठन्तीत्यत्र ऋतोङीति गुणस्य तिस्रः पश्येत्यत्र प्रथमयोः इति पूर्वसवर्णदीर्घस्य प्रियतिस्रः आगतः प्रियतिस्रः स्वमित्यत्र ऋतौ इति उत्वस्य रत्वम् अपवादः इत्यर्थः बाध्य सामान्य चिंतायां स्वविषये प्राप्तस्य सर्वस्य बाधादिति भावः विशेष चिंतायां तु यदि अत्र बाध्य विशेष चिंता आश्रियते तथा सति मध्ये पठिताः अपवादाः पूर्वान् विधिन् बाधन्ते नोत्तरान् एवञ्च अष्टाध्याय्याम् आदौ प्रथमयोः पूर्वसवर्णः तदनन्तरं जसि च तदनन्तरं रित उत तदनन्तरं अचिररितः अन्ते वर्तते ङितोङि रितोङि सर्वनामस्थानयोः इति सूत्रम् अत्र यदि बाध्य सामान्य चिंतापक्षः नाश्रियते बाध विशेष चिंतापक्षः आश्रियते तथा सति अचिररितः इति सूत्रेण विधीयमानेन रेफादेशेन पूर्वसवर्ण दीर्घ उत्वयोरेव अपवादता स्यात् कथं मध्ये पठिताः अपवादाः पूर्वान् विधिन् बाधन्ते नोत्तरान् एवञ्च एवं क्रमः वर्तते अत्र प्रथमयोः पूर्वसवर्णः अत्र रित उत जसि च एवञ्च अत्र अचिररितः अन्ते वर्तते सप्तमाध्यायस्य द्वितीयपादस्य सप्तसंख्याकं दशसंख्याकं सूत्रं वर्तते अचिररितः तदन्ते अस्ति ऋतोङि सर्वनामस्थानयोः इति सूत्रं ततः अग्रे एवञ्च मध्ये अयम् अचिररितः इति अपवादशास्त्रम् इदं मध्ये पठितं वर्तते तस्मात् मध्ये पठिताः अपवादाः पूर्वान् विधिन् बाधन्ते नोत्तरान् तथा च पूर्वसवर्ण दीर्घ उत्वयोरेव बाधकता स्यात् अचिररितः इति सूत्रेण विधीयमानस्य रेफादेशस्य ऋतोङि सर्वनामस्थानयोः इति सूत्रेण विधीयमानस्य गुणस्य बाधकता न स्यात् अतः तस्यापि बाधकता इष्यते अतः अत्र बाध्य सामान्य चिंतापक्ष एव आश्रितो वर्तते बाध विशेष चिंतापक्षः न आश्रितो अस्ति विशेष चिंतायां तु मध्ये अपवादाः इति न्यायेन दीर्घोत्वयोः एव बाधः स्यान्न तु गुणस्य सामान्य विशेष पक्षौ च जाति व्यक्ति पक्षल लक्ष्यानुरोधात् व्यवस्थितौ इति
कयटादौ स्पष्टम् इति कैयटादौ स्पष्टम् इति प्रौढमनोरमायाः मूलग्रन्थः। अत्र कदा बाध्य सामान्य चिंतापक्षः आश्रियते, कदा बाध विशेष चिंतापक्षः आश्रियते, तर्हि व्याकरण शास्त्रे द्विधा ही अपवादता दृश्यते। क्वचित् एकः विधि एकमेव विधिम अपवादतया बाधते, यथा वृद्धिरेचि इति सूत्रम आद्गुणः इति एकमेव सूत्रम बाधते अपवादत्वात्। सर्वत्र अचिपरतः अवर्णाद् अचिपरतः पूर्वपरयोः स्थाने गुण एकादेशः प्राप्तः वर्तते। एवंच देव ऐश्वर्यम् इत्यत्रापि आद्गुणः इति सूत्रेण गुणः प्राप्तः। यदि सर्वत्रापि गुण एव स्यात् तर्हि वृद्धिरेचि इति सूत्रेण विधीयमानायाः वृद्धेः निरवकाशता स्यात्। अतः निरवकाशो विधिः अपवादाय कल्प्यते इति नियमेन गुणस्य वृद्धिः बाधिका भवति अपवादत्वात्। अत्र यत् शास्त्रं बाध्यं भवति तत् शास्त्रं व्यापक शास्त्रं, यत् बाधकं शास्त्रं भवति तत् व्याप्य शास्त्रम्। एवंच व्यापक शास्त्रस्य व्याप्य शास्त्रेण बाधः। व्यापक शास्त्रस्य व्याप्य शास्त्रेण बाधः इत्यस्य व्यापकतावद् विषयताक शास्त्रस्य व्याप्यतावद् विषयताक शास्त्रेण बाधो भवति। विषयता अत्र शाब्दबोधीया विषयता गृह्यते। तथा च आद्गुणः इति शास्त्रस्य शाब्द आद्गुणः इत्यस्मात् वाक्यात् जायमानः शाब्दबोधः यः वर्तते, तादृश शाब्दबोधीया विषयता अजव्यवहित पूर्वत्व विशिष्ट अवर्णत्वावच्छिन्न विषयता। यत्र यत्र एजव्यवहित पूर्वत्व विशिष्ट अवर्णत्वावच्छिन्न विषयता अस्ति। एजव्यवहित पूर्वत्व विशिष्ट अवर्णत्वावच्छिन्न विषयता इत्यस्य यत्र एचि परतः पूर्वम् अवर्णः वर्तते, यत्र एचि परतः पूर्वम् अवर्णः अस्ति, देव ऐश्वर्यम् इत्यादौ एचि परतः पूर्वम् अवर्णः वर्तते। अतः तस्मिन् अवर्णे शाब्दबोधीया एजव्यवहित पूर्वत्व विशिष्ट अवर्णत्वावच्छिन्न विषयता अस्ति। तत्रैव अजव्यवहित पूर्वत्व विशिष्ट अवर्णत्वावच्छिन्न विषयतापि वर्तते। यत्र यत्र एजव्यवहित पूर्वत्व विशिष्ट अवर्णत्वम् अस्ति तत्र सर्वत्रापि अजव्यवहित पूर्वत्व विशिष्टावरणत्वम् अस्त्येव। अतः अजव्यवहित पूर्वत्व विशिष्ट विशिष्टावरणत्वावच्छिन्न विषयता व्यापक विषयता भवति। एजव्यवहित पूर्वत्व विशिष्ट अवर्णत्वावच्छिन्न विषयता व्याप्य विषयता भवति। तथा च यत्र व्यापकता भवति व्याप्यता भवति तत्र व्यापकतावच्छेदकः कश्चन धर्मः कल्पनीयः, व्याप्यतावच्छेदकोऽपि कश्चन धर्मः कल्पनीयः। अत्र व्यापकतावच्छेदक धर्मः भवति तद्व्यक्तित्वम्, व्याप्यतावच्छेदक धर्मोऽपि तद्व्यक्तित्वम्। तर्हि यत्र तद्व्यक्तित्वावच्छिन्न व्यापकतावद् विषयताक शास्त्रस्य तद्व्यक्तित्वावच्छिन्न व्याप्यतावद् विषयताक शास्त्रेण बाधः, तादृश स्थले बाध्य विशेष चिंतापक्षः आश्रियते। अर्थात यत्र तद्व्यक्तेः तद्व्यक्त्या बाधः एकस्य शास्त्रस्य एकेन शास्त्रेण बाधः, तत्र बाध्य विशेष चिंतापक्षः। अवगम्यते वा? अवगम्यते न वा? यत्र एकस्य शास्त्रस्य एकेन शास्त्रेण बाधः तत्र बाध्य विशेष चिंतापक्षः। क्वचित् उभयोः शास्त्रयोः अपवादत्वात् बाधकता इष्यते। अन्यत्र च बहूनाम् इत्युक्ते अनेकेषां शास्त्राणाम् अपवादत्वात् बाधकता भवति। तद् यथा
अकस्सवर्णे दीर्घः इदं शास्त्रम् इको यणचि अथ च आद्गुणः इति उभयोः शास्त्रयोः अपवादत्वात् बाधकं भवति। यथा श्री ईश अत्र इको यणचि इति सूत्रेण यणादेशः प्राप्तः, दैत्य अरि इत्यत्र आद्गुणः इति सूत्रेण गुणादेशः प्राप्तः। एवञ्च इको यणचि आद्गुणः इत्यनयोः उभयोः शास्त्रयोः अपवादत्वात् बाधकत्वम् अकस्सवर्णे दीर्घः इति सूत्रेण विधीयमानस्य सवर्ण दीर्घ एकादेशस्य इष्यते, तदैव लक्ष्य सिद्धि स्यात्। एवञ्च अकस्सवर्णे दीर्घः इदं शास्त्रं बाधक शास्त्रं भवति। आद्गुणः इको यणचि एतत् शास्त्रद्वयं बाध्य शास्त्रं भवति। अत्र यदि बाध्य विशेष चिंता पक्षः आश्रियेत तथा सति तद्व्यक्तित्वेन रूपेण बाधकता स्यात्। तर्हि यदि एकस्य विधेः बाधकः अकस्सवर्णे दीर्घः इति सूत्रं स्यात्, तर्हि अपरत्र अर्थात् इको यणचि इत्यस्य यदि अपवादः अकस्सवर्णे दीर्घः अयं विधि स्यात्, तर्हि आद्गुणः इत्यस्य अपवादः न स्यात्। तथा च दैत्य अरिः इत्यत्र सवर्ण दीर्घः न सिद्धः स्यात्। अतः अत्र उभयोः शास्त्रयोः बाधकता इष्यते। तत्र केन रूपेण बाधकता भवति? तर्हि अत्र यस्य बाधकत्व यस्य विधेः बाधकत्वं तस्य विधेः व्यापकतावद् विषयताक शास्त्रपदेन ग्रहणं, यस्य बाध्यत्वं तस्य व्याप्यतावद् विषयताक शास्त्रपदेन ग्रहणं। तर्हि अत्र व्यापकतावत् शास्त्रं भवति आद्गुणः इको यणचि इति शास्त्रं। कथम्? अत्र व्यापकता कथं वर्तते? तद्व्यक्तित्वेन रूपेण न व्यापकता, अपितु अन्यतरत्वेन रूपेण व्यापकता। यतोहि यत्र यत्र अकस्सवर्णे दीर्घः इति सूत्रस्य प्राप्तिः वर्तते तत्र सर्वत्रापि आद्गुणः इको यणचि इति अन्यतरच्छास्त्रस्य प्राप्तिः अस्ति न वा? अस्ति। यतोहि यत्र अकस्सवर्णे दीर्घ इत्यस्य कुत्र प्राप्तिः? श्री ईशा, दैत्य अरि, विष्णु उदय इत्यादिषु स्थलेषु अकस्सवर्णे दीर्घः इति शास्त्रस्य प्राप्तिः वर्तते। तत्र सर्वत्रापि आद्गुणः इको यणचि इति अन्यतर शास्त्रस्य प्राप्तिः अवश्यं वर्तते। अतः आद्गुणः इको यणचि इति शास्त्रद्वय प्रयोज्य शाब्दबोधीय विषयता अन्यतरत्वेन रूपेण व्यापक विषयता भवति। अतः अन्यतरत्वावच्छिन्न व्यापकतावद् विषयताक शास्त्रं भवति आद्गुणः इको यणचि इति अन्यतर शास्त्रं। तस्य शास्त्रस्य अकस्सवर्णे दीर्घः इति सूत्रेण बाधः। तर्हि यत्र द्वयोः शास्त्रयोः बाधः भवति तत्र बाध्य सामान्य चिंतापक्षेन बाधः, अथवा अनेकेषां शास्त्राणां यत्र बाधकत्वं तत्रापि बाध सामान्य चिंतापक्षेन बाधकत्वं। यथा इरराम अपवादः, इर अर आर इत्येतेषां त्रयाणामपि अपवादता वर्तते। अतएव सिद्धांत कौमुद्यां तृतीय खंडे इरराम अपवादता इति वर्तते। तत् अग्रे अहं व्याख्यास्यामि। एवञ्च अत्र इर् अर्थात् उपधायांच इति उपधायाश्च इति सूत्रेण विधीयमानेन इकारादेशेन इकारादेशस्य उर्रित् इति सूत्रेण विधीयमानेन ऋकारादेशेन बाधः भवति। एवञ्च अर् पुगन्त लघुपधस्य च इति सूत्रेण विधीयमानस्य गुणस्य बाधः। एवञ्च मृजेर् वृद्धि इति सूत्रेण विधीयमानायाः वृद्धेः बाधः भवति उर्रित् इति सूत्रेण विधीयमानेन ऋकारादेशेन। अतएव इरराम अपवादः अत्र त्रयाणां शास्त्राणाम् अपवादत्वात् बाधकत्वं वर्तते।
तर्हि यत्र द्वयोः शास्त्रयोः बाधकत्वं त्रयाणां शास्त्राणां वा बाधकत्वं तत्र तादृशस्थले बाध्य सामान्य चिन्तापक्षः आश्रियते। प्रकृतस्थलेपि एकस्य विधेः बाधकत्वं नास्ति, अपितु त्रयाणां विधीनां बाधकत्वं वर्तते। अतः अत्रापि लक्ष्यानुरोधेन बाध्य सामान्य चिन्तापक्ष एव आश्रियते, न तु बाध विशेष चिन्तापक्षः। एवं खलु? अतएव अत्र बाध्य सामान्य चिन्तापक्षेन अपवादता स्वीकृता वर्तते। यदि बाध्य विशेष चिन्तापक्षेन अपवादता स्यात् तर्हि मध्ये अपवाद न्यायेन गुण दीर्घयोः दीर्घ उत्वयोरेव अपवादता स्यात्, न तु गुणस्य। गुणस्य इत्यनेन ऋतोङि सर्वनामस्थानयोः इति सूत्रेण विधीयमानस्य गुणस्य अपवादता न स्यात् इति मनोरमा ग्रन्थस्य आशयः। अत्र शब्दरत्नकारैः उच्यते यत् प्रियतिस्रस्तिष्ठन्ति इत्येतत् उदाहरण घटक तिस्रः इति पदं तिस्रस्तिष्ठन्ति इत्येतत् वाक्य घटक तिस्रः इति पदं प्रियतिस्र इत्यादेः अपि उपलक्षणम्। कथम्? अत्र प्रिय यदि अचिररितः इति सूत्रेण विधीयमानः रेफादेशः जसि न स्यात् तदापि तिस्रः इति प्रयोगस्य सिद्धिः भवितुम् अर्हति। कथं भवितुम् अर्हति? तर्हि अचिररितः इति सूत्रस्य भाष्ये भगवता भाष्यकृता एकं वार्तिकं पठितम्। जसि रादेशो वक्तव्यः गुणपरत्वात् तिस्रि अस् इति स्थिते अत्र अचिररितः इति सूत्रेण रेफादेशोऽपि प्राप्तः वर्तते, अथ च जसि च ऋतोङि सर्वनामस्थानयोः इति सूत्रेण गुणः अपि प्राप्तः वर्तते। अत्र यदि अचिररितः इति सूत्रेण रेफादेशः न स्यात् तावतापि जसि रादेशो वक्तव्यः गुणपरत्वात् इति वार्तिकेन अत्र रादेशो भविष्यति। अतः तिस्रस्तिष्ठन्ति इत्येतत् वाक्य घटक तिस्रः इति शब्दः जसि रादेशस्य अपवादतायाः उदाहरणं भवितुं नार्हति, तस्मात् तिस्रः इति पदं प्रियतिस्रः प्रियचतस्रः इत्यादेः अपि उपलक्षणं वर्तते। अत्र यदि प्रियत्री शब्दात् जस् विभक्तौ जसि परतः गुणबाधकत्वम् अपवादत्वात् रादेशस्य न स्यात्, तथा सति प्रियतिस्रः प्रियचतस्रः तिष्ठन्ति इति वाक्य घटक प्रियतिस्रः प्रियचतस्रः इत्यादेः सिद्धि न स्यात्। कथं न सिद्धि स्यात्? तर्हि वार्तिकेन जसि तिस्रि शब्दस्य रादेशो वक्तव्यः गुणपरत्वात्, गुणपरत्वात् इत्यस्य भैरवमिश्रेण गुणस्य परत्वात् इति अर्थः कृतः। अर्थात् रादेशापेक्षया ऋतोङि सर्वनामस्थानयोः इति सूत्रेण विधीयमानः गुणः परः वर्तते। तस्मात् जसि रादेशः अपि प्राप्तः गुणोऽपि प्राप्तः, तथा च परत्वात् गुण एव भविष्यति, न तु रादेशः। अतः रादेश विधानार्थं पृथक्तया वार्तिकम् आरम्भणीयम्। तिस्रि शब्दस्य रादेशो वक्तव्यः गुणपरत्वात्। तर्हि अनेन वार्तिकेन यत्र स्वतन्त्रः तिस्रि शब्दः वर्तते तत्रैव रादेशः भविष्यति। समास घटक तिस्रि शब्दस्य स्थाने रादेशः न भविष्यति, यतोहि विशिष्य तिस्रि शब्दस्य वार्तिके उपादानात्। अतः प्रियत्री शब्दात् स्त्रीत्व विवक्षायां यदा अन्य
स्त्रियः अन्य पदार्थता वर्तते प्रियाः त्रयः यस्याः सा प्रियत्री तदानीं त्रि शब्दस्य स्थाने तिसरी आदेशः त्रिचतुरोः स्त्रियां तिसरी चतस्री इति सूत्रेण तर्हि प्रिय तिसरी जस् इति स्थिते अत्र जसि तिसरी शब्दस्य रादेशो वक्तव्यः गुणपरत्वात् इति भाष्यवार्तिकेन रादेशः भवितुं नार्हति अतएव प्रिय तिस्रः इत्यादि प्रयोग सिद्ध्यर्थम अचिररितः इति सूत्रेण विधीयमानस्य रेफादेशस्य गुणबाधकत्वम् इष्यते इति शब्दरत्नकाराणाम् आशयः। हाँ गुणपरत्वात् इत्यत्र तिसरी शब्दस्य रादेशः वक्तव्यः गुणपरत्वात् इति भाष्यवार्तिके विशिष्य तिसरी शब्दस्य उल्लेखः वर्तते। अत्र कस्मात् जस् विभक्ति वर्तते समुदायात् जस् विभक्ति वर्तते तर्हि वार्तिकस्य चरितार्थता कुत्र जाता यदा तिसरी शब्दात् जस् विभक्तिः वर्तते तस्यां स्थितौ रादेश विधानेन वार्तिकस्य चरितार्थता जाता। अत्र यद्यपि अपवादत्व परत्वात् गुणादेशः प्राप्नोति तथापि अपवादत्वात् रादेशः भविष्यति अतः अपवादत्वात् अत्र रादेशः इदम् एकम्। द्वितीयं यत् इदं वार्तिकं प्रत्याख्यातं वर्तते। कुतः प्रत्याख्यातं वर्तते कुतः शब्दरत्नकार इत्युक्ते हरिदीक्षितस्य किं तात्पर्यं यत् इदं वार्तिकं प्रत्याख्यातं वर्तते। कथं प्रत्याख्यातम् अस्ति तिसरी शब्दस्य रादेशः वक्तव्यः गुणपरत्वात् इति वार्तिकम् अस्ति। तिसरी जस् इत्यवस्थायां गुणः अपि प्राप्तः रादेशः अपि प्राप्तः। अत्र परत्वात् गुण एव भविष्यति रादेशः न भविष्यति अतः वार्तिकस्य आरम्भः खलु। तर्हि परत्वात् बाधकत्वं कदा भवति यदा विप्रतिषेधः स्यात्। विप्रतिषेधः इत्युक्ते अन्यत्रान्यत्र लब्धावकाशयोः युगपद एकस्मिन् लक्ष्ये प्राप्तिः विप्रतिषेधः। तर्हि अचिररितः इति सूत्रस्य अप्राप्ति योग्य स्थले क्वचित् गुणस्य चरितार्थता वक्तव्या एवंच ऋतोङि सर्वनाम स्थानयोः इति सूत्रस्य अप्राप्ति योग्य स्थले अचिररितः इत्यस्य चरितार्थता वक्तव्या। तर्हि ऋतोङि सर्वनाम स्थानयोः इति सूत्रस्य अप्राप्ति योग्य स्थले पंचमी विभक्तौ द्वितीया बहुवचने षष्ठ्येक वचने अचिररितः इत्यस्य चरितार्थता वर्तते किंतु अचिररितः इत्यस्य अप्राप्ति योग्य स्थले ऋतोङि सर्वनाम स्थानयोः इति सूत्रेण विधीयमानस्य गुणस्य चरितार्थता नास्ति। ऋतोङि सर्वनाम स्थानयोः इति सूत्रेण कुत्र गुणः विधातव्यः वर्तते ङि अर्थात सप्तम्येक वचने सर्वनाम स्थानयोः परयोः एवं खलु। तर्हि ङि सर्वनाम स्थान संज्ञक प्रत्यये परतः गुणः विधातव्यः। तर्हि गुणस्य अचिररितः इति सूत्रस्य अप्राप्ति योग्य स्थले चरितार्थता सावकाशता न वर्तते। उभयोः अन्यत्रान्यत्र लब्धावकाशयोः शास्त्रयोः यदा एकस्मिन् लक्ष्ये प्राप्तिः तदा एव विप्रतिषेधः भवति। विप्रतिषेधे सति परत्वात् परस्य बलवत्वं वर्तते। अत्र विप्रतिषेधः न वर्तते यतोहि गुणस्य कुत्र सावकाशता गुणस्य क्वचित् सावकाशता न वर्तते। यदि उच्यते गुणस्य सावकाशता अस्ति कुत्र हे कर्तः इत्यादौ गुणस्य सावकाशता वर्तते तत्र अचिररित इत्यस्य प्राप्ति नास्ति। तर्हि भाष्यकारैः उच्यते तत्रापि ऋतोङि सर्वनाम स्थानयोः इति सूत्रेण न गुणस्य प्राप्तिः अपितु संबुद्धि निमित्तकः गुणः वर्तते। तत्र ह्रस्वस्य गुणः इति सूत्रेण संबुद्धि निमित्तकः गुणः वर्तते। अतः कुत्र न
गुणस्य सावकाशता कुत्र वक्तव्या यत्र अचिररितः इति सूत्रस्य प्राप्तिः न स्यात् तादृशस्थले। विप्रतिषेधः इत्युक्ते अन्यत्रान्यत्र लब्धावकाशयोः अर्थात ययोः विध्योर्मध्ये विप्रतिषेधः उच्यते तत्र अन्यतरस्य विधेः अप्राप्तियोग्यस्थले अन्यतरस्य विधेः चरितार्थता वक्तव्या। यथा विप्रतिषेधे परं कार्यम् इति शास्त्रस्य परत्वात् कुत्र प्रवृत्तिः वृक्षेभ्यः इत्यत्र बहुवचने झल्लेत् इति सूत्रस्य परत्वात् प्रवृत्तिः भवति एवं खलु। अत्र बहुवचने झल्लेत् इति सूत्रस्य अप्राप्तियोग्यस्थले रामाय इत्यत्र सुपिच इत्यस्य प्राप्तिः अस्ति तत्र विप्रतिषेधे परं कार्यम् इत्यस्य बहुवचने झल्लेत् इत्यस्य प्राप्तिः अस्ति नास्ति। तर्हि बहुवचने झल्लेत् इति शास्त्रस्य अप्राप्तियोग्यस्थले रामाय इत्यत्र सुपिच इत्यस्य प्राप्तिः अस्ति खलु। एवञ्च यत्र सुपिच इति शास्त्रस्य प्राप्तिः न वर्तते रामेषु अत्र सुपिच इति शास्त्रस्य प्राप्तिः नास्ति ययादिषु परकत्वाभावात्। सुपिच इति शास्त्रस्य अर्थः अदन्ताङ्गस्य दीर्घः स्यात् ययादौ सुपि। तर्हि ययादिषु परकत्वाभावेन रामेषु इत्यत्र सुपिच इत्यस्य प्राप्तिः नास्ति। तर्हि सुपिच इत्यस्य अप्राप्तियोग्यस्थले बहुवचने झल्लेत् इत्यस्य चरितार्थता अस्ति न वा? अस्ति। तर्हि उभयोः शास्त्रयोः अन्यत्रान्यत्र लब्धावकाशता प्राप्ता लब्धावकाशता वर्तते। वृक्षभ्यस् इत्यवस्थायाम् उभयोः शास्त्रयोः एकस्मिन् लक्ष्ये एव प्राप्तिः भवति अतएव विप्रतिषेधः एवं खलु। अत्रैव उच्येत यदि रामेषु इत्यत्र बहुवचने झल्लेत् इति शास्त्रस्य प्राप्तिः न वर्तते अत्रैव प्राप्तिः अस्ति तदा विप्रतिषेधः उद्भावयितुं न शक्यते। तस्मात् सुपिच इति सूत्रस्य अप्राप्तियोग्यस्थले बहुवचने झल्लेत् इत्यस्य चारितार्थ्यं वक्तव्यं। बहुवचने झल्लेत् इति शास्त्रस्य अप्राप्तियोग्यस्थले सुपिच इति शास्त्रस्य चारितार्थ्यं। तर्हि अन्यत्र लब्धावकाशता उभयोः शास्त्रयोः भवति। वृक्षभ्यस् इत्यत्र एकस्मिन् लक्ष्ये एककालावच्छेदेन उभयोः शास्त्रयोः प्राप्तिः अस्ति अतः परत्वात् सुपिच इति सूत्रेण दीर्घं प्रबाध्य बहुवचने झल्लेत् इति सूत्रेण इत्थं भवति। प्रिय तिस्री अस् अथवा तिस्री अस् इत्यवस्थायाम् अत्र उभयोः शास्त्रयोः अचिररितः अथ च ऋतोङि सर्वनामस्थानयोः इत्यनयोः शास्त्रयोः एककालावच्छेदेन प्राप्तिः वर्तते। किन्तु ऋतोङि सर्वनामस्थानयोः इति शास्त्रस्य अचिररितः इति शास्त्रस्य अप्राप्तियोग्यस्थले चरितार्थता नास्ति। तस्मात् अत्र विप्रतिषेधः न जातः। विप्रतिषेधाभावे अत्र परत्वात् गुणस्य बाधकत्वं न प्राप्तम्। किं किम् अत्र यत्र क्रोष्टारौ इत्यादौ ऋतोङि सर्वनामस्थानयोः इति सूत्रेण गुणस्य प्राप्तिः किन्तु अपवाद अचिररितः इति शास्त्रस्य या अपवादता वर्तते सा अपवादता अन्यतमत्वेन रूपेण अपवादता अस्ति तद्व्यक्तित्वेन रूपेण अपवादता न वर्तते। यतोहि त्रिजवत् क्रोष्ठु इति सूत्र भाष्ये एव भगवता भाष्यकृता बाध्य सामान्य चिंता पक्षेनैव अपवादता उक्ता वर्तते। तर्हि बाध्य सामान्य चिंता पक्ष एव भगवतः भाष्यकारस्य अभिप्रेतः वर्तते। बाध्य विशेष चिंता पक्षः न अभिप्रेतः। तर्हि बाध्य सामान्य चिंता पक्षे एव तिसृ शब्दस्य रादेशः गुणपरत्वात् इति वार्तिकस्य आरम्भः वक्तव्यः खलु। तर्हि बाध्य सामान्य चिंता पक्षे क्रोष्ट्रि औ इत्यवस्थायामपि तत्र यणस्य प्रथमयोः यणः प्रथमयोः पूर्वसवर्ण इति सूत्रेण विधीयमानस्य पूर्वसवर्ण दीर्घस्य प्राप्तिः अस्ति न वा? अस्ति। अतः अपवादता अस्ति चेत् अन्यतम विषयता यदि क्वचित् वर्तते, अन्यतम विषयता इत्युक्ते यस्य यस्य शास्त्रस्य अपवादता अस्ति तादृश अन्यतम शास्त्रस्य अप्राप्तियोग्य स्थले चारितार्थ्यता वक्तव्या। अन्य अत्र अचिररितः इति शास्त्रस्य प्राप्ति मास्तु, तथापि
इको यणचि इति सूत्रेण विधीयमानस्य यणादेशस्य प्रथमयोः पूर्वसवर्णः इति सूत्रेण विधीयमानस्य पूर्वसवर्णस्य सवर्णदीर्घस्य प्राप्तिः अस्ति न वा? अतः अन्यतम शास्त्र घटक बाध्य विषयता तत्र वर्तते। तस्मात् त्रिजवत्प्रोष्ठुः इति सूत्र भाष्ये एव भगवता भाष्यकृता बाध्य सामान्य चिंता पक्ष एव सिद्धांतितो वर्तते इति हरिदीक्षितैः त्रिजवत्प्रोष्ठुः इति सूत्र भाष्ये स्पष्टमेतत् इति शब्दरत्ने इयं पंक्तिः वर्तते। अतः बाध्य सामान्य चिंता पक्षम आश्रित्यैव अपवादता परत्वात् बाध्य सामान्य चिंता पक्षे एव परत्वात् गुणस्य बाधकत्वं वक्तव्यं, किंतु गुणस्य तो क्वचित् सावकाशता न वर्तते। अतएव भगवान भाष्यकारः अस्तु वा कथंचित् गुणस्य सावकाशता तथापि अपवादत्वात् रादेशः बाधते। तत्र भाष्ये अचिररितः इति सूत्रस्य भाष्ये न च कर्ता इत्यत्र गुणस्य सावकाशता तत्रापि संबुद्धि निमित्तकः गुणः। तदनन्तरम् अस्तु वा हे मातः इत्यत्र चरितार्थता तत्र अम्बार्थ नद्योर हरस्वः इति सूत्रेण हरस्वस्य हरस्वादेशः प्राप्तः परजन्यवल् लक्षण प्रवृत्तिः। तत्र हरस्वादेशोऽपि प्राप्तः एवञ्च संबुद्धि निमित्तकः गुणः अपि प्राप्तः। तर्हि कः स्यात्? तर्हि परत्वात् तत्र संबुद्धि निमित्तकः हरस्व एव स्यात्। अतः अत्रापि सावकाशता न वर्तते। तदनन्तरम् एकदेशिना उक्तं यत् अत्र इष्टानुरोधेन गुणः एव कर्तव्यः वर्तते खलु। तर्हि उच्यते हे मातः इत्यत्र गुणः एव कर्तव्यः वर्तते। तर्हि उच्यते हरस्वादेशे कृतेपि गुणस्तु कर्तव्यः अस्त्येव, अतः आदौ एव गुणः करिष्यते। तर्हि भगवान् भाष्यकारः वदति अस्तु कथंचित् गुणस्य सावकाशता तथापि अपवादत्वात् रादेशः गुणं बाधते। अनेन भाष्येन बाध्य सामान्य चिंता पक्ष एव ध्वनितः भवति। त्रिजवत्प्रोष्ठुः इति सूत्र भाष्येपि भगवता भाष्यकृता बाध्य सामान्य चिंता पक्ष एव आश्रितः एवं खलु। तर्हि प्रिय तिस्रस्तिष्ठन्ति इति वाक्य घटक तिस्रः इति पदं प्रिय तिस्रः प्रिय चतस्रः इत्यस्यापि उपलक्षणम्। बाध्य सामान्य चिंता पक्षः त्रिजवत्प्रोष्ठुः इति सूत्र भाष्ये भगवता भाष्यकृता उक्तः वर्तते इति हरिदीक्षितानाम् आशयः। तदनन्तरं शब्दरत्ने यदि बाध्य सामान्य चिंता पक्षः स्यात् तर्हि मध्ये पठिताः अपवादाः पूर्वान् विधिन् बाधन्ते नोत्तरान् इति परिभाषया अचिररितः इति सूत्रेण विधीयमानस्य रादेशस्य दीर्घ उत्वयोरेव अपवादता स्यात् न तु गुणस्य इति दीक्षितैः उक्तम्। तदुपरि शब्दरत्नकाराणां शंका वर्तते यत् इदानीं बाध्य विशेष चिंता पक्षेपि उभयोः शास्त्रयोरेव बाधकता कदा स्यात्? यदा मध्ये पठिताः अपवादाः पूर्वान् विधिन् बाधन्ते नोत्तरान् अस्याः परिभाषायाः प्रवृत्ति स्यात् तदा। किन्तु इयं परिभाषा कुत्र प्रवर्तते? तर्हि परिभाषायां मध्यपद प्रयोगस्वारस्य यत्र अनेकं विधिं प्रति अपवादता भवति तत्रैव अस्याः परिभाषायाः प्रवृत्तिः। मध्ये अपवादाः पूर्वान् विधिन् बाधन्ते नोत्तरान् अस्याः परिभाषायाः कुत्र प्रवृत्तिः? यदा अनेकं विधिं प्रति अपवादता भवति तदा एव अस्याः परिभाषायाः प्रवृत्तिः इति कुतः ज्ञायते? तर्हि परिभाषायां मध्य शब्दस्य पाठस्वारस्य मध्यत्वं नाम किं? तर्हि यत् किंचित् पूर्व अवधि निरूपितं यत् किंचित् परावधि निरूपितमेव मध्यत्वं वर्तते। तर्हि मध्यत्वं पूर्वपर उभय निरूपितमेव मध्यत्वं भवति। अत्र पश्यन्तु, अत्र मध्यत्वं वर्तते न वा? तर्हि एतत् परनिरूपितमपि मध्यत्वम् अस्ति, पूर्वनिरूपितमपि मध्यत्वं वर्तते। तर्हि अयं मध्यः वर्तते इति कथनेन
अस्मात् पूर्वः कोऽपि विधिः अस्ति, अस्मात् परः अपि कोऽपि विधिः वर्तते। तर्हि यत्र अनेक विधिं प्रति अपवादता तत्रैव मध्ये पठिताः अपवादाः पूर्वान् विधिन् बाधन्ते नोत्तरान् इति परिभाषायाः प्रवृत्तिः। अत्र तु अनेक विधिं प्रति अपवादता न वर्तते, अर्थात व्यक्तिपक्षाभिप्रायेण शंका वर्तते इति भैरवमिश्राः वदन्ति। अत्र एकैकां व्यक्तिं प्रति अपवादता वर्तते। यथा अचिररितः इति सूत्रम् एकां प्रथमयोः पूर्वसवर्णे इति सूत्ररूपां व्यक्तिं बाधते। अनेक विधिं प्रति अपवादता नास्ति व्यक्तिपक्षे, अपितु एकैक विधिं प्रति अपवादता अस्ति। तथा सति मध्ये अपवाद न्याय इत्यस्य प्रवृत्ति एव न स्यात्। किंच अत्र लक्ष्यानुरोधेन लक्ष्ये एकस्याः विधे एव क्वचित् प्राप्तिः भवति, न तु एकस्य विधे एव प्राप्तिः भवति, सर्वस्य विधेः न प्राप्तिः। यथा तिस्रि ङि इत्यवस्थायाम् अत्र ऋतो ङि सर्वनामस्थानयोः इति शास्त्रेण गुणस्य प्राप्तिः। अत्र जसि च इति सूत्रेण गुणस्य प्राप्तिः नास्ति। प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घस्य प्राप्तिः न वर्तते। अथ च ऋत उत इति सूत्रेण विधीयमानस्य उदादेशस्यापि प्राप्तिः नास्ति। कस्य प्राप्तिः वर्तते? केवलं ऋतो ङि सर्वनामस्थानयोः इति सूत्रस्यैव प्राप्तिः। अतः एकस्मिन् लक्ष्ये प्रियतिस्रि सप्तम्येकवचने प्रियतिस्रि इत्यादौ एकस्मिन् लक्ष्ये एकस्याः एव सूत्रव्यक्तेः प्राप्तिः वर्तते। तामेव व्यक्तिम् अचिररितः इति सूत्रेण विधीयमानः रेफादेशः बाधते, न तु अत्र अनेकेषां विधीनां प्राप्तिः नास्ति। तर्हि अनेकेषां विधीनां प्राप्ति अभावे मध्ये अपवाद न्याय इत्यस्य प्राप्तिः परिभाषायाः विषयता न वर्तते। तर्हि अनया परिभाषया दीर्घ उत्वयोः रेव अपवादता स्यात्, न तु गुणस्य इति कथनम् असंगतं स्यात्। तदा शब्दरत्नकारैः उच्यते सत्यं व्यक्तिपक्षेपि एकैकां व्यक्तिम् अचिररितः इति सूत्रेण विधीयमानः रेफादेशः बाधते इति स्वीक्रियते एव। तर्हि गुणस्य बाधकता अस्ति। ऋतो ङि सर्वनामस्थानयोः इति सूत्रेण विधीयमानस्य गुणस्य बाधकता, प्रथमयोः पूर्वसवर्णः इति सूत्रे पूर्वसवर्ण दीर्घस्य बाधकता। तर्हि पूर्वसवर्ण दीर्घस्य बाधकता या वर्तते, अचिररितः इति शास्त्रनिष्ठा या बाधकता, सा बाधकता प्रथमा द्वितीया संबंधी अच मात्र विषयता रूपा बाधकता। अर्थात यम अचिररितः इति सूत्रनिष्ठा या बाधकता, तस्याः बाधकतायाः विषयः कः वर्तते? केवलं प्रथमा द्वितीया मात्र विषयं बाधकत्वमस्ति, अथवा ङस् घटक अकार मात्र विषयक बाधकत्वं वर्तते, अथवा ङि सर्वनाम स्थान संज्ञक प्रत्यय मात्र विषयकत्वं अचिररितः इति सूत्रनिष्ठं बाधकत्वं वर्तते इति शंका संभावनायां संदेह निवृत्त्यर्थं मध्ये अपवाद न्यायस्य प्रवृत्ति स्यादेव। यतोहि मध्ये प्रथमा द्वितीया संबंधी अच मात्र विषयकत्वं अचिररितः इति सूत्रनिष्ठम् अपवादत्वम्, अथवा ङि सर्वनाम स्थान संज्ञक प्रत्यय निमित्तम् अचिररितः इति सूत्रनिष्ठं बाधकत्वम्, अथवा ङस् संबंधी अकार मात्र विषयकम् अचिररितः इति सूत्रनिष्ठं बाधकत्वम् इति संभावना इति शंकायां, शंका स्यादेव व्यक्तिपक्षे, अस्याः शंकायाः निवृत्त्यर्थं
मध्ये अपवाद न्याय इत्यस्य प्रवृत्तिः भवत्येव। यद्यपि व्यक्तिपक्षे अनेक विधेः अपवादता न वर्तते, अनेकं विधिं प्रति अचिररितः इति सूत्रस्य अपवादता न वर्तते, किन्तु अत्र शंका अनेक विधि विषयिणी वर्तते, शंका अनेक विधि विषयिणी वर्तते। अतः अस्याः शंकायाः निवृत्त्यर्थं मध्ये अपवाद न्यायस्य अत्र प्रवृत्तिः सुपपादयितुं शक्यते इति शब्दरत्नकाराणाम् आशयः। पठन्तु इदानीं शब्दरत्नग्रन्थः। तिस्रस्तिष्ठन्तीति इदं प्रियतिस्रौ इत्यादेः मपर्यन्तस्य इति उदाहृतस्य उपलक्षणम्। आदिपदेन प्रियचतस्रः इत्यस्य ग्रहणम्। बाध्य सामान्येति इदञ्च त्रिज्वत्क्रोष्टुः इत्यत्र भाष्ये स्पष्टम्। इदञ्च भवद्भिः शङ्का कृता खलु, क्रोष्टारौ इत्यत्र अचिररितः इत्यस्य प्राप्तिः न वर्तते, तर्हि इदं त्रिजवत्क्रोष्टुः इति सूत्रभाष्ये बाध्य सामान्य चिन्तापक्ष एव भगवता भाष्यकृता सिद्धान्तितो वर्तते। तर्हि यत्र एकेन अपवादत्वेन अभिमतेन शास्त्रेण अनेकेषां विधीनां बाधकत्वं वर्तते इष्यते, तत्र बाध्य सामान्य चिन्तापक्षेणैव बाधकत्वं। बाध्य विशेष चिन्तापक्षेण बाधकत्वं कुत्र? यत्र एकं विधिं एकः विधिः बाधते, आद्गुणः वृद्धिरेचि, अत्र आद्गुणः इति एकमेव विधिं वृद्धिरेचि इत्येकः विधिः बाधते। तादृशस्थले बाध विशेष चिन्तापक्षेणापि बाधकत्वं वक्तुं शक्यते। किन्तु यत्र अनेकेषां विधीनाम् अपवादत्वात् बाधकत्वम् इष्यते, तादृशस्थले तु बाध्य सामान्य चिन्तापक्षेणैव बाधकत्वम् इति त्रिजवत्क्रोष्टुः इति सूत्रभाष्ये वर्तते। इदानीं मपर्यन्तस्य इति एकं सूत्रं वर्तते, अधिकारसूत्रं। मपर्यन्तस्य इति सूत्रस्य व्याख्यानावसरे भगवता भाष्यकृता प्रियतिस्रः प्रियचतस्रः इति उदाहरणं प्रदत्तं वर्तते। तर्हि मपर्यन्तस्य इति सूत्रस्य व्याख्यानावसरे उदाहृतस्य प्रियतिस्रः प्रियचतस्रः इति शब्दस्यापि उपलक्षणं वर्तते। तिस्रस्तिष्ठन्ति इति सूत्रघटक तिस्रः इति शब्दः। एवं खलु? अन्यथा स्वकपोलकल्पित उदाहरणमादाय इदानीं सूत्रस्य चारितार्थता सूत्रस्य अपवादता वा वक्तुं न शक्यते। तदा शब्दरत्नकारः कथयति यत् प्रियतिस्रः प्रियचतस्रः इति मदीयम् उदाहरणं न वर्तते, अपितु मपर्यन्तस्य इति सूत्रभाष्ये भगवता भाष्यकृता स्वयमेव इदम् उदाहृतं वर्तते। बाधः इति अनन्तरस्येति न्यायाश्रयणे उत्वस्यैव बाधः स्यादिति बोध्यम्। अनन्तरस्य विधिर्भवति प्रतिषेधो वा इति न्यायस्य यदि आश्रयणं क्रियते चेत् अचिररितः इति सूत्रेण विधीयमानेन रेफादेशेन ऋत उत इति सूत्रेण विधीयमानस्य उत्वस्यैव अपवादता स्यात्। तदानीमपि बाध्य विशेष चिन्तापक्ष एव। अतः बाध्य विशेष चिन्तापक्षे मध्ये अपवाद न्यायस्य प्रवृत्त्या अथ च अनन्तरस्य विधिर्भवति प्रतिषेधो वा इति न्यायस्य प्रवृत्त्या च इष्टस्य बाधकत्वं न सिद्धं स्यात्। ननु यत्र अनेकविधिं प्रति येन नाप्राप्य अपवादत्वं प्राप्तं तत्र व्यवस्थापका मध्ये अपवादा इत्यादि न्यायाः। प्रकृते च प्रभावस्य न केनापि येन नाप्राप्तिरिति चेन्न किमिदं येन नाप्राप्ति न्यायेन पूर्वसवर्ण दीर्घ अपवादतया प्रथमा द्वितीया मात्र विषयम् उत पूर्वसवर्ण दीर्घापवादतया प्रथमा द्वितीया मात्र विषयम् उत ऋतवतो इत्यपवादतया पंचमी षष्ठी मात्र विषयम् उत ऋतोनीति गुणापवादतया सर्वनामस्थान निमात्र विषयम् इति संशये व्यवस्थापकांक्षया
तन्न्यायप्रवृत्तेः हाँ, एवं तर्हि अत्र अयं ग्रन्थः अवगतः न पुनः बोधयामि। अत्र पूर्वं मनोरमायां मध्ये पठिताः अपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् अस्याः परिभाषायाः यदि प्रवृत्ति स्यात् बाध्य विशेष चिंता पक्षे तदा अचिररितः इति सूत्रेण विधीयमानेन रेफादेशेन दीर्घोत्वयोरेव बाधकता स्यात् न तु गुणस्य एवं खलु इति उक्तं प्रौढमनोरमायाः मूले। अत्र आशंका वर्तते, हरिदीक्षितैः आशंक्यते यत् मध्ये बाध्य विशेष चिंता पक्षेपि मध्ये अपवाद न्यायस्य कथं प्रवृत्ति स्यात्, यतोहि मध्ये अपवाद न्यायस्य कदा प्रवृत्तिर्भवति यथा अनेकं विधिं प्रति अपवादता निश्चीयते तदा एव मध्ये अपवाद न्यायस्य प्रवृत्तिः। मध्ये अपवाद न्याय घटक मध्य पद प्रयोग स्वारस्यात्, यतोहि मध्ये पठिताः अपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान्। अत्र मध्य शब्दस्य पाठः अस्ति खलु। मध्यमत्वं पूर्वापर उभय निरूपितमेव मध्यत्वं भवति। मध्यत्वं पूर्वापर उभय निरूपितमेव मध्यत्वं भवति। अयं मध्ये वर्तते। मध्ये इत्युक्ते अस्मात् पूर्वः अपि कोऽपि छात्रः वर्तते, अस्मात् परः अपि कोऽपि छात्रः वर्तते, तदा एव अयं मध्यमः छात्रः। तर्हि परिभाषा घटक मध्य पद प्रयोग स्वारस्यात् इदम् अवगम्यते। न्यूनातिन्यूनं यत्र विधिद्वयं प्रति अचिररितः इति शास्त्रस्य अपवादता स्यात् तदा एव मध्ये अपवाद न्यायस्य प्रवृत्तिः। अत्र तु यदा व्यक्तिपक्षः आश्रियते तर्हि एकैकां व्यक्तिं प्रति अचिररितः इति शास्त्रस्य अपवादता वर्तते। एवं खलु। यदि एकैकां व्यक्तिं प्रति अपवादता वर्तते तर्हि अनेक विधिं प्रति अपवादता नागता। अतः मध्ये अपवाद न्यायस्य प्रवृत्ति न स्यात् तर्हि बाध्य विशेष चिंता बाध्य विशेष चिंता पक्षेपि गुण दीर्घ उत्वानाम अपवादता भवेदेव। किमर्थम उच्यते बाध्य सामान्य चिंता पक्षे एव त्रयाणाम अपवादता अस्ति इति शंका। तस्य समाधानं वर्तते यत् व्यक्तिपक्षे भवतां भैरवी टीकायां व्यक्तिपक्षाभिप्रायेण अयं शंका ग्रन्थः वर्तते इति भैरवमिश्रैः उक्तम्। तर्हि व्यक्तिपक्षाभिप्रायेण शंका अस्ति, व्यक्तिपक्षे एव समाधानं वर्तते। तर्हि अत्र एकैक व्यक्तिं प्रति अपवादता तु व्यक्तिपक्षे स्वीक्रियते। तर्हि अत्र तिस्रः व्यक्तयः वर्तन्ते। प्रथमयोः पूर्वसवर्णः इति एका व्यक्ति, न ऋतोङि सर्वनामस्थानयोः इति द्वितीया व्यक्ति, ऋत उत इति तृतीया व्यक्ति। तर्हि अत्र व्यक्तित्रयं वर्तते। तदा शंका स्यात् यत् अचिररितः इति सूत्रम् अपवादभूतं सूत्रं वर्तते। तर्हि अपवाद सूत्रे अपवादता भवति। तर्हि अचिररितः इति सूत्रस्य अपवादता प्रथमा द्वितीया मात्र विषयिणी वर्तते अथवा ङसिङस् प्रत्यय मात्र विषयिणी वर्तते अथवा ङि सर्वनाम स्थान संज्ञक मात्र प्रत्यय विषयिणी वर्तते इति शंका स्यात्। अस्याः शंकायाः निवृत्त्यर्थं
मध्ये अपवाद न्यायस्य प्रवृत्तिः स्यादेव। यदा मध्ये अपवाद न्यायस्य प्रवृत्तिः भवति तदा अस्याः शङ्कायाः निवृत्तिर्भवति। कथं? मध्ये अपवाद न्यायस्य प्रवृत्तिः स्यात् तर्हि मध्ये पठिताः अपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान्। इदानीं शङ्का अवगता खलु? कीदृशी शङ्का स्यात्? यत् अपवादत्वं नाम बाधकत्वं। तर्हि बाधकत्वं कुत्र अस्ति? अचिररित इति सूत्रे बाधकत्वं वर्तते। बाधकत्वं बाध्यत्वनिरूपितं भवति। तर्हि अचिररितः इति सूत्रनिष्ठा बाधकता अथवा बाधकत्वं प्रथमा द्वितीया प्रत्यय मात्र विषयकं वर्तते। आहोस्वित ङसि ङस् प्रत्यय मात्र विषयकं वर्तते अथवा ङि सर्वनाम स्थान संज्ञक प्रत्यय मात्र विषयकत्वं विषयकं बाधकत्वं वर्तते इति शङ्का स्यात्। अस्याः शङ्कायाः निवृत्त्यर्थं मध्ये अपवाद न्यायस्य प्रवृत्तिः स्यात्। यदा मध्ये अपवाद न्यायस्य प्रवृत्तिः क्रियते तदा शङ्कायाः उत्थितिः न स्यात् इति वक्तव्यं खलु। तर्हि मध्ये अपवाद न्यायस्य प्रवृत्तिः क्रियते तदा अचिररितः इति सूत्रनिष्ठम् अपवादत्वं प्रथमयोः पूर्वसवर्णः रित उत इति सूत्रद्वय निष्ठ बाध्यता निरूपित बाधकत्ववद् एव वर्तते इति निश्चयः जातः। तर्हि निश्चयानन्तरं पुनः संशयः भवितुं नार्हति। निश्चयः संशयं प्रति प्रतिबन्धको भवति। यदा संशयः वर्तते, यदा संशयानन्तरम् अन्यतरस्याः कोटेः निश्चयः भवति तदा संशयस्य निवृत्तिः। अत्र चषकः वर्तते न वा इति संशयः। यदा केनचित् प्रमाणेन अत्र चषकः अस्ति इति निश्चयः जातः तदनन्तरं पुनः अत्र चषकः अस्ति न वा इति संशयः भवितुं नार्हति। तर्हि मध्ये अपवाद न्यायस्य यदा प्रवृत्तिः तदा पूर्वपठित सूत्रद्वय बाधकत्वमेव अचिररितः इति शास्त्रस्य इति निश्चयः जातः न वा? तदनन्तरं संशयः न भवितुमर्हति। अतः व्यक्तिपक्षेपि संशय निवर्तकतया अचिररितः इति शास्त्रस्य अचिररितः न मध्ये अपवाद न्यायस्य प्रवृत्तिः स्यादेव इति शब्दरत्नकाराणाम् आशयः। अब अधुना पठन्तु। इदानीं तु व्यक्तिपक्षाभिप्रायेण अस्ति खलु। बाध्य सामान्य चिंता पक्षाभिप्रायेण सिद्धान्ते कः पक्षः आश्रितः? बाध्य विशेष चिंता पक्षः। तर्हि बाध्य विशेष चिंता पक्षाभिप्रायेण अत्र ऋतोङि सर्व मद विषये यद्यत् प्राप्तं तत् सर्वं मया बाध्यते। अचिररितः इति सूत्रस्य विषये लक्ष्ये ऋतोङि सर्वनाम स्थानयोः इत्यस्य प्राप्ति अस्ति न वा? अस्ति। तर्हि ऋतोङि सर्वनाम स्थानयोः इति सूत्रेण प्राप्तं गुणमपि अचिररितः इति सूत्रेण विधीयमानेन रेफादेशेन बाध्यते। बाध्य सामान्य चिंता पक्षे। ननु यत्र अनेकविधिं कृते येन नाप्राप्य अपवादत्वं प्राप्तं तत्र व्यवस्थापका मध्ये अपवादा इत्यादि न्यायाः। प्रकृते च रभावस्य न केनापि येन नाप्राप्तिरिति चेन्न किमिदं येन नाप्राप्य न्यायेन पूर्वसवर्णदीर्घापवादतया प्रथमा द्वितीया मात्र विषयम् उत ऋतौ इति अपवादतया पंचमी षष्ठी मात्र विषयम् उत ऋतोङीति गुणापवादतया सर्वनामस्थान निमात्र विषयमिति संशये व्यवस्थाकांक्षया तन्न्याय प्रवृत्तेः सुपवादित्वात्। अग्रे अस्तु। इदानीं गुणदीर्घोत्वानाम् अपवादः अस्याः पंक्तेः व्याख्यानं काशिका ग्रंथे, न्याय ग्रंथे अथ च प्रक्रिया कौमुदी ग्रंथे
यत् कृतं वर्तते तत् भट्टोजिदीक्षितेभ्यः न रोचते, अतः भट्टोजिदीक्षितैः तत्तद् व्याख्यानस्य क्रमशः अत्र खण्डनं क्रियते। आदौ काशिकाकारस्य न्यासकारस्य च किं मतं? तर्हि किञ्चित् कालानन्तरं भवेत् चायं एतेषामपि सज्जते। हाँ हाँ एवं एतत् तावत् एवं तस्य 10 निमेषानन्तरं जी गुरुजी। बुध्यते सर्वैः।